महिम्नः पारन्ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वय गिरः अथा वाचस्वमतिपरिणामावधिकृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानन्तवचमहिमा वामनसयोः अतद्व्यावृत्यायञ्चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीतावाचः परमममृतं निर्मितवतः तव ब्रह्मन् किं वा अपि सुरगुरोर्विस्मयपदम् मम त्वेतां गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यै यत्तत् सृषु गुणभिन्ना सुतनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमीह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थोहतधियः कुतर् कोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयवन्तोऽपि जगताम् अधिष्ठातारङ्किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयीसाङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषाम् नृणामेको गम्यः त्वमसि पयसामर्णव इव महोक्षः खट् ङ्गं परशुरजिनं भस्मफणिनः कपालञ्चेति यत्तव वरदतन्त्रोपकरणम् सुरास्तान्ता वृद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रव्याद्ध्रव्ये जगति गदतिव्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिह्रेमित्वा न खलु ननु दृष्टा मुखरता तवैश्वर्यै यत्नाद्यदुपरिविरिञ्चिर्हरिरधः परिच्छेतुं वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत स्वयन्तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्यत्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहू नभृतरणकण्डूपरवशान् शिरःपद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजवनं बलात्कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वयि ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सुत्राम्णो वरदपरमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रन्तस्मिन्वरिवसितरित्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविशंसंभृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते जगति जयिनो यस्य विशिखाः स पश्यन्नीषत्वा मितरसुरसाधारणमभूत् स्मरः स्मरस्मर्तव्यात्मा न हि परिभवः महीपादाघाताद् व्रजति सहसा संशयपदं पदं, पदं विष्णोर्भ्राम्यद्भुजपरिहरुग्णग्रहगणं मुहुर्दयौर्दौस्थयात्यनिवृतजटा ताडिततटा जगद्रक्षायै त्वं ननु वामैव विभुता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारायः कृशतलघुदृष्टः शिरसि ते जगद्वीपाकारञ्जलधिबलयन्ते न कृतमित् रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधक्षोस्ते को यन्त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुधियः हरिस्ते साहस्रं कमलबलिमाधायपदयोः यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगतां क्रतौ सुप् ते जाग्रत्वमसि फलयोगे क्रतुमतां क्वकर्मप्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्षक्रतुषु फलदानप्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्त्विज्यं शरणदसदस्याः सुरगणाः क्रतुभ्रेशस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुश्रद्धा श्रद्धा प्रजानाथन्नाथ प्रसभमभिकं स्वान्दुहितरं गतं रोहिद्भूतां रिरमयिषु वृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्यजति न स्वलावन्याशंसा दृतदनुशमन्नाय तृणवत् पुरःपृष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात् अवैतित्वा त्वामद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचराः चिता भस्मालेपसृगपि नृकरोटीपरिकरः अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्मर्तॄणां वरदपरमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमविधायात्तमरुतः प्रहुशत्रो माणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमः त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमत्वमुधरणिरात्मात्वमिति च परिच्छिन्नामेवन्त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तं वयमिहतु यत्त्वं न भवसि त्रयी तिस्रो वृत्तिस्त्रिभुवनमथोत्रीनपि सुरान् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृती तुरीयन्ते धामध्वनिभिरवरुन्धानमणुभि समस्तव्यस्तन्त्वां शरणदगृणात्योमिति पदम् भव रुद्रः पशुपतिरथोऽग्रः सह महान् तथा भीमेषाना वितियदभिधा अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रिया यास्मै धाम्ने भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति क्लेशवश्यं क्वचेदम् वच तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधाद्वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं कज्जलं सिन्धुपात्रे लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदासार्वकालम् तदपि तव गुणानाम् ईशपारन्न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तैस्तोत्रमेतच्चकार अहर हरनवद्यन्धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्ना परो देवो महिन्नो नापरा स्तुतिः अघोरान्ना परो मन्त्रो नास्ति तत्त्वं गुरोः परं दीक्षादानन्तपस्तीर्थं ज्ञानैयागादिका क्रियाः महिम्नस्तव पाठस्य कलान्नार्हन्ति कुसुमदशननामा सर्वगन्धर्वराजः शशिधरवरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्त्यरोषात् स्तवनमिदमकार्षीद् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रम् यङ्गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवमीश्वरवर्णनं तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालन्द्विकालं वा लय्यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल् बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भू पतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः यदक्षरपदभ्रष्टं मात्रा तु यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीदपरमेश्वर विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर